श्री गुरुभ्यो नमः अथ श्रीमन्नारायणीयम् षड्विंशतितमं दशकम् गजेन्द्रमोक्षवर्णनम् इन्द्रुद्युम्न पाण्डेयकण्डादिराजः त्वद्भक्तात्मा चन्द्रनादौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्त्यमादित्यकामम् कुम्भोद्भूतसंवृतक्रोधभारः सप्तात्मा त्वं हस्तिभूयं भजेति क्षप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मद्यभाजित्रिकूटे क्रीडन् शैले यूतपोयौवशाभिः सर्वा जन्तुनत्यवर्तिष्ठशक्त्या त्वद्भक्त्यानां कुत्र नोत्कर्षणाभः स्वेनस्तेना दिव्यदेशात्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते धर्मतात् तस्य सरस्यां यूथैः सार्धं त्वत्प्रणन्नोभिरेमे हूवुस्तावद्देवलस्याभिशापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शक्त्यर्थं शान्तितोऽस्ति स्वकानां त्वत्सेवाया वैभवा दुर्निरोधं युध्यन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्धैः नक्राक्रान्तं हस्तिवर्यव्यदास्त्वं पार्थिव्यक्तप्राप्तिनं ज्ञानभक्तिः शुण्डो क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं सोऽस्रं सोऽन्वगादीत् परात्मन् श्रुत्वा सोऽस्रं निर्गुणस्तं समस्तं ब्रह्मेशाद्यैनाकमित्यप्रयाते सर्वास्मासं भूरिकारुण्यवेगात् प्रेक्षितो भूस्फुरस्तात् हस्तीन्द्रत्वं हस्तपद्मेन धृत्वा चक्रेण स्त्वन्नक्रवर्यव्यदायीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्स्वारूप्यं दीप्यतेऽस्मे हे तद्वृत्तं तं त्वाञ्चमाञ्च प्रगेयः गाह्ये सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि पातालयेश ओ इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मवतारवर्णनं नाम दुर्वाससुर सुरवनितापदिव्यमार्यं शक्राय स्वयमुपताय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानां शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः
నిర్వాణ ప్రభవ సమం భవంతమాపు బ్రహ్మాద్యై స్తుత మహిమా చిరంతదానీ ప్రాదుష్యన్ వరద పురః పరేణ ధామ్నా హే దేవాదిది చకులైర్విధాయ సంధిం పీయూషం పరిమథతేది యశాస్వం సందానం కృతవదితే కృతవది దానవైసు సురౌఘే మంతానన్నయతి మదేన మంతరాద్రిం భ్రష్టేస్మిన్ భదర మివోష్వహన్ ఖగేంద్రే సత్యస్థౌ వినిహితవాన్ పయః పయోధౌ ఆధాయ ధృతమథ వాసుకిర్వరత్రాం పాదౌధౌ వినిహిత సర్వబీజజాలే ప్రారబ్ధే మథన విదౌ సురాసురైసైహి వ్యాజాస్త్వం భుజగముఖే కరో సురారీ క్షుబ్ధాద్రౌ క్షుభిత జలోదరే తదానీ దుగ్ధాబ్ధౌ గురుతర భారతో నిమగ్నే దేవేషు వ్యథితతమేషు తత్రియైషి ప్రాణైషి కమటతనుం కఠోరపృష్ఠాం వజ్రాధిస్థితర కర్పరేణ విష్ణు విస్తారా పరిగతలక్షయోజనేన అంబోదే కుహగతేన వష్మణాత్వం నిర్మగ్నం క్షితి ధరానథ మూర్ధినేథ మూర్ మున్నినేథ ఉన్మగ్నే ఝటితి తథా ధరాధరేంద్రే నిర్మేథుర్దృఢమిక సమ్మదేన సర్వే ఆవిశ్యద్వితయ గణేపి సర్పరాజే వైవశ్యం పరిశమయన్నవీవృధస్థాన్ ఉద్ధామభ్రమణ జవోన్నమద్గిరీంద్రన్యస్థైకస్థిరతరహస్తపంకజన్త్వా అభ్రాంతే విధిగిరిషాదయః ప్రమోదా ఉద్భ్రాంతా నునువురు పాతపుష్పవర్షా దైత్యౌఘే భుజగముఖా నిలేన దప్తే తేనైవ త్రిదశకులేపి నిక్కించిదార్థే కారుణ్యాతవ కిల దేవవారివాహా ప్రావర్షం నమరగణన్ గణాన్న దైత్యసంఘాన్ ఉద్భ్రాంత్యద్ బహుతిమినక్రచక్రవాహే తత్రాబ్ధౌ చిరమథితేపి నిర్వికారే ఏకస్వం కరయుగ కృష్ట సర్పరాజః సమ్రాజన్ పవనపురేష పాహి రోగాత్ ఇతి శ్రీమన్నారాయణీయే క్షీరాబ్ధిమథనే కూర్మావతార వర్ణనం నామ సప్తవింశతితమం దశకం సమాప్తం నారాయణాఖిల గురో భగవన్నమస్తే నారాయణాఖిలగురో భగవన్నమస్తే అథ శ్రీమన్నారాయణీయం అష్టావింశతితమం దశకం అమృతమథనే కాలకూటాద్యుత్పత్తివర్ణనం లక్ష్మీస్వయంవరవర్ణనం అమృతోత్పత్తివర్ణనం నామ గరళంతరణానలం పురస్తా జలదేరుద్విజగాలకాలకూటం అమరస్తుతివాదమోదనిఘ్నః గిరిశస్తన్నిపభౌ భవత్ప్రియార్థం విమతత్సుసురాసురేషు జాతా సురవిస్తామృషిశ్శున్యధాతృధామన్ అయరన్నమభూతదేవరత్నం ద్యుతృష్టాప్సరసురేషు తాని
जगदीश भवत्परातदानी कमनीया कमलाबभूवदेवी अमलामवलोक्यया विलोलः सकलोऽपि स्पृहया बभूवलोकः त्वयि दत्तकृते तदैव देव्यै त्रिसहेन्द्रो मणिपीठिका व्यदारी सकलोपकृताभिषेचनीयैः ऋषयस्तां श्रुतिभिः श्रुतिगीर्भिरभ्यभिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धपदपाङ्गैरवभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहारप्रमुखैः सा ममरदयोन्वभूषन् वरणस्रजमातभृङ्गनादां तदतीकसाकुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशदृगिणादिसर्वदेवान् गुणबाजोऽप्यवृमुक्तदोषलेशान् अववृष्य सदैव सर्वरं ये विहिताव्ययनयापि दिव्यमाला उरसा तरसा ममानिधैना भुवनानां जननी मनन्यभावा त्वदुरो विलसत्तदीक्षणक्षीपरिवृष्ट्य परिपुष्टमासविश्वम् अतिमोहनविभ्रमा तदानि मदयन्ती खलु वारुणी निरागा तमसः पदवी मदा स्वमेनातधि सम्माननय महासुरेभ्यः करुणाबुधसुन्दरस्तदा त्वं ननु दन्वन्तरीरुत्थितोऽम्बुराशु पुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्थिं हर मारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं नाम अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकम् देवानामृतो ऋतोपलब्धिप्रकारवर्णनन् उद्गच्छतस्तवकरादमृतंहरत्सु दैत्येषु नान् तान् शरणाननुनीय देवान् सद्यस्तिरोदधिथदेव भवत्प्रभावा उद्यस्वयुत्यखलः दितिजा बभूवुः श्यामामृचापि वयसापि तनुं तदानीम् प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलकं परिमुच्य सर्वे कृष्णाकुलाप्रतियुयुत्स्वगुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामि मामित्यारूढराग् विवशानभियाचतो विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यारपन्नपि सुविश्वसितान् तानीहि मोदा सुधा कलशमेषु दधत्सु स्वात्वं दुश्चेष्टितं मम सगध्वमिति ब्रुवाण पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदा सुदान्तम्
अस्मा स्वियं प्रणिहि नीत्य सुरेषु तेषु चोषंसि तेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो त्वत्तस्तुदाहरणयोग्यफलं परेषु सत्त्वागते त्वयि सुरैः खलु ते प्रगृह्णन् घोरेथमूर्च्छति गरणे फलिदैत्यमायाव्यामोहिते सुरगणे त्वमिहाविरासीः पङ्कालनेमिमथमालिमुखाञ्जगन्थशक्रोजघानबलिजम्बबलान् समप्सपाकान् शुष्कार्ध्रदुष्करवधेनमुचौचलूनेवेन नारदगिरान्यृणोरणन्त्वम् योषावपुर्धनुजमोहनमाकितन्ते श्रुत्वा विलोकनकुतूहलवान्महेशगभूतैः समङ्गिरिजया चकतपतन्ते श्रुत्वा ब्रवीदभिमदन्त्वमथो निरोधाः आरामसीमणिषकन्दुकदातलीला त्वामेष वीक्ष विगलद्वसना मनो भूवेगादनङ्गरि उरङ्गसमालिलिङ्ग भूयो विविधृतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत् परमार्थबोधः त्वन्मानिव्रस्तवमहत्त्वमुवाच देव्यै तत्तादृशत्वमववात निकेतनाथ इति श्रीमन्नारायणीये देवानमृतलोत्पलब्धप्रकारवर्णनम् त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलेर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरा त्रिलोकी चक्रे वशे सतवचक्रमुखादभीतः पुत्रार्जिदर्शनवशादतिर् पुत्रार्जिदर्शनवशादधितिर्विषण्णातङ्काश्यपन् निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि प्रयो व्रताख्यं साद्वादशाकमचर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राजतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्न यासीः पङ्काश्यपे तपसि सन्नदधत्तदानी प्राप्तोऽसि गर्भमतिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुष्यदिने भवन्तं पुण्याशमन्तमभिवशति पुष्पवर्षैः अशाकुले सुरकुले क्रतुतुर्यघोषे वज्वाज्जलिं जय जयेति नुतः क्रतृभ्या त्वन्तक्षणे पटुतमौ वटुरूपमाधाः तावत्प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाश नाक्षवलयाधिभिरच्यमानः ते दीप्यमानवपुरीशकृताग्निकार्यः
बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमूजितगौरवं प्राव्यावृण्वतेन धरणी जलयन्नयासीः छत्रं परोष्मतिरणार्थमिव ददानः दण्डं च दानवजनेष्विभसन्निधातुं स्थानर्मतोत्तरतटे हयमेधशाला भासे दुषि त्वयि रुचातवरुद्धनेत्रैः भास्वान्मेषदघनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशाङ्के आनीतमाशुभृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या रमेत सुकृती परिणिज्यपादौ तत्तोऽयमन्वधृतमूर्ध्नि तीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतो नुनुतदिन् ततिदन्नितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य गिरोभिलाल्यं सत्त्वो विभो गुरुपुरालयपालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमगप्रेक्षणा सर्वथापि पामाराध्यन्नजितरचयन्न जलि सञ्जगात मत्तकिन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनभवमवनीवापि सर्वं प्रदास्ये कामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यस्तु सेकं शमयितुमना दैत्यवंशप्रशंसन् भूमिपादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीति तु निगदिते कस्य हास्यन्नपा स्यात् विश्वेशां त्रिपदमिह कियाचसे बालिशत्वं सर्वा भूमि वृणु किममुने ज्वालपत्वां सदृप्यन् यस्मादर्पा त्रिपदपरिपूज्यक्षमः क्षेपवादान् बन्धं चासावगमदत कोऽपि दाढोपशान्त्यै पादत्रय्या यदि न मुदितो विश्चवैनापि दृष्ट्ये तुष्येत्युक्तेऽस्मिन् वरद भवते धातु कामेथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरै यमिति व्यक्तमेवाभभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशक्तो विदैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय चित्रं सकलमपि प्रार्थयत्तो यपूर्वं निःसन्देहं दिति कुलपतौ त्वय्यशेषार्पणं तत् यातन्वाने मुमुचुर्षयत् सामरापुष्पवर्षणं दिव्यं रूपं तव च तदिदं पश्यता विश्वभाजा उच्चैरुच्चैरवृधदवदीकृत्य विश्वाण्डभाण्डम्
तत्पादाग्रन्निजपथगतम् पुण्डरीकोद्भवोऽसौ पुण्डीतोयैरसि च दबुनाद्यच्छलम् विश्वलोकान् हर्षोत्कर्षासु बहुननृते केचरैरुत्तसेऽस्मिन् भेरीनिघ्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनु त्वनुमतिमृते भर्तुरारब्धयुधाः देवोपेते भवदनुचरे सङ्गताभङ्गमापन् कालात्मा यौ वसति पुरतो यद्वशाताब्जितास्मः किं वो युद्धैरिति बलिगिरा एथ पातालमापुः पाशै बद्धन् पथगपतिना दैत्यमुच्चैरवादीः पाथी कन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणयभगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवी त्वाम् दर्पोजित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेऽस्तु त्रिदिव विजयी वासवत्स्वं च पश्चात् मत्सायुज्यं भज च पुनरेद्यन् मृगुन्माद्बलिन्तं विप्रैः सन्तानितमखवर पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्प दलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वादिंश्चित् त्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुराहयग्रीवमहासुरेण शष्टान्तराद्योद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादितेषु वेदेष्वधिस्तः किल मत्स्यरूपम् सत्यव्रतस्य भ्रमिलाधिभर्तुः नदी जले दर्पयतस्तदानी कराञ्जलौ सञ्जलिताकृतिस्त्वम् आदृश्यतः कश्चन पालमीनक क्षिप्तञ्जले त्वाचकितौ विलोक्य निन्द्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीञ्चकूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिनाभयोधिं पृष्टो मुना कल्पदिदृशुक्षुमेनं सप्तागमास्वेति तदन्नयासीः प्राप्ते त्वदुक्ते अनिवारिधारापरिप्लुते भूमितले मुनीन्द्रक सप्तर्षिभिः सार्धमपारवारुण्योद्गूर्णमान शरणैययौ त्वां धरा त्वदादेशकरीमवाप्तानौरूपिणी मारुरुः सदा ते तत्कम्पकम्प्रेषु चतेषु भूयः त्वत्वम्बुदेरा त्वमम्बुदेरा विरभूर्मगीयान् जशाकृतियोजनलक्ष्यधीतां तदा तदानमुच्चैस्तरतेजसं त्वां निरीक्षतुष्टा त्वतुङ्गशृङ्गे धरणिं दबुन्दुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संसूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारी कल्पावधौ सप्तमुनीन् पुरोवते प्रस्ताप्य सत्त्वौ व्रतभूमिपन्तं वैवस्वताख्यं मनुमाद्दधानः
योदादयग्रीवमभिधृतो भूः स्वतुङ्गशिङ्गक्षतवक्षदन्तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे तदानक प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीयम् मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते।